उत्पादकं यत् प्रवदन्ति बुद्धेरधिष्ठितं सत्पुरुषेण सांख्याः व्यक्तस्य कृष्णस्य तदेकबीजम् अव्यक्तमीशं गणितं च वन्दे श्रीगुरुभ्यो नमः। मम नाम राघव, अहं शास्त्री द्वितीयवर्षे पठनस्मि। सम्प्रति अहं सदसत्करणी विचारः इति विषयस्वीकृत्य यथामति वच्मि। भास्कराचार्याः स्वकीय बीजगणिते सदसत्करणी विचारणार्थं श्लोकान् निगदन्ति। ते यथा संकलितमितकरणी खण्डानि वर्गराशोषु वर्गे करणी तृतीये करणी द्वितीये सतुल्यरूपाणि करणी षड्के तिसॄणां दशसु चतस्रीणां तिथिषु पंचानां रूपकृते प्रोष्यं पदं ग्राह्यं चेदन्यथानुसत्क्वापि उत्पत्स्यमानैव मूलकरण्याल्पया चतुर्गुणया यासामपवर्तस्या रूपकृतेस्ता विशोध्यासु अपवर्तादपि लब्धा मूलकरण्यो भवन्ति ताश्चापि शेषविधिना तेना भवन्ति तदा मूलम् असत् इति। एतेषु श्लोकेषु चत्वारः नियमाः उक्ताः सदसत्करणी विचारणार्थम्। एते चत्वारः अपि नियमाः एकस्मिन् उदाहरणे समन्विताः भवन्ति। तत् उदाहरणं यथामति प्रतिपादयामि। उदाहरणं 4080 तुल्याः करण्यश्च 17 रूपयुक्तास्तत्र कृतौ किं पदं ब्रूहि। अर्थात् 4080 तुल्याः करण्यश्चेत् 17 रूपयुक्ताः, तत्र पदं ब्रूहि। अत्र 17 रूपवत् संख्या वर्तते। 40 करणी 80 करणी 200 करणी वर्तते। अत्र पूर्व उक्तेषु नियमेषु प्रथमनियम एकादिसङ्कलितमितकरणी खण्डानि वर्गराशोषु अत्र कथं प्रवर्तते इति चेत् अस्मिन् उदाहरणे एका रूपवत् संख्या वर्तते, अन्याः करण्यः वर्तन्ते। यस्मिन् उदाहरणे रूपवत् संख्या भवेत् इतोपि करण्यः भवेयुः, तर्हि प्रथम उदाहरणानुसारेण सत्करणी इति सिद्ध्यते। अधुना अग्रे गणितकरणार्थं वर्गे करण्या यदि वा करण्यो तुल्यानि रूपाणि अथवा बहुना विशोधये रूपकृते पदेन शेषस्य रूपाणि युतोनितानि इत्यादिना अत्र या रूपे संख्या वर्तते तस्याः संख्यायाः वर्गः कर्तव्यः। वर्गः क्रियते चेत् 89+200 लभ्यते। अधुना अग्रे अस्मिन् उदाहरणे तिस्रः करण्यः सन्ति। वर्गे करणी तृतीये करणी द्वितीये तुल्यरूपाणि इत्यादिना यस्मिन् उदाहरणे तिस्रः करण्यः भवन्ति तत्र द्वयोः करण्योः योगं कृत्वा रूपकृतेः विशोध्य मूलं ग्राह्यम्। अत्र विशोधनार्थं करणीद्वयं 4080 स्वीक्रियते। अनयोः द्वयोः करण्योः योगं 20+100 भवति। अधुना एतत् रूपकृतेः विशोध्यते चेत् 49+100 लभ्यते। अधुना अस्य मूलः कर्तव्यः। मूलः क्रियते चेत् अस्याः अत्र यत् फलं प्राप्तं तत् रूपकृतेः विशोध्यते चेत् अत्र 9, अत्र 6, अत्र 1। अधुना अस्य मूलः कर्तव्यः। मूलः क्रियते चेत् 13 लभ्यते। अधुना यत् फलं प्राप्तं तत् रूपे संख्या वर्तते तत्र योगः वियोगः कर्तव्यः। अस्य योगः क्रियते चेत् 30, वियोगः क्रियते चेत् चतुष्टयम्। अधुना
यत् प्राप्तं तस्य द्वाभ्यां भागः कर्तव्यः। भाज्यते चेत् अत्र 15 अत्र 2 इति प्रथम बह्वीकरणी 15 लघ्वीकरणी 2 प्राप्यते। अधुना यत् प्राप्तं तत्र उत्पत्स्यमानेव मूलकरण्या चतुर्गुणया यासामपवर्तस्या रूपकृते विशोध्या, अर्थात तृतीय नियमानुसारेण सदसत्करणी विचारणार्थं करण्ये प्राप्तौ तत्र या लघ्वीकरणी वर्तते तत् चतुर्भिः गुणनीयं। गुण्यते चेत् 8 प्राप्यते। या संख्या प्राप्ता तया ययोः द्वयोः करण्योः योगः कृतं तत्र अपवर्तनं भवेत्। अधुना प्रथमा करणी 40, द्वितीया करणी 80। यदि 8 भागाहारे अथवा अपवर्तनं क्रियते चेत् साक्षात् अपवर्तनं भवति। 8 भाज्यते चेत् 10 लभ्यते। 8 40 भाज्यते चेत् 5 लभ्यते। अर्थात तृतीय नियमानुसारेण इयं करणी सत्। अग्रे गणितः पुनः कर्तव्यम्। अधुना अत्र करणी 15 करणी 2 इति प्राप्तम्। अत्र या बह्वीकरणी अस्ति तस्याः करण्याः वर्गः कृत्वा रूपकृतेः विशोध्य। अधुना 15 अस्यः वर्गः क्रियते चेत् 25 अधिक 600 इति लभ्यते। अधुना या करणी अवशिष्टा तस्य विशोधनं क्रियते। विशोध्यते चेत् अधुना मूले करणी बह्वी तयोर्या इत्यादिना क्रियते। अधुना यत् बह्वी करणी प्राप्ता तस्य वर्गः कर्तव्यः। 15 वर्गः कर्तव्ये चेत् समद्विघातः कृतिरुच्यते इत्यनेन वर्गः क्रियते चेत् पंचविंशति अधिक 200 लभ्यते। अधुना या करणी अवशिष्टा तस्या करण्या विशोधनं कर्तव्यः। विशोध्यते चेत् अत्र 25 लभ्यते। अधुना अस्य मूलं कर्तव्यं। मूलं क्रियते चेत् 5 इति लभ्यते। यत् प्राप्तं तत्र रूपकृतेः संस्कारः कर्तव्यः। 15 5 अनयोः योगः, 15 5 अनयोः वियोगः कर्तव्यः। योगः क्रियते चेत् 20, वियोगः क्रियते चेत् 10। अधुना द्वाभ्यां भागाहारः कर्तव्यः। भाज्यते चेत् अत्र 10 अत्र 5 इति प्राप्यते। अधुना पूर्वं यत् प्राप्तं तत्र करणी 2 इति अवशिष्टम्। अधुना इतोपि करण्यौ प्राप्तौ। अधुना करणी 2, करणी 10, करणी 5 इति प्राप्तम्। अत्र अग्रे गणितं विहितं, तस्मात् अत्र चतुर्थनियमपि संगच्छते। सम्प्रति यदि पश्यामः
ये चत्वारः नियमा उक्ता तेषां सार इत्थं वर्तते यत् वर्गः प्राप्तं या वर्गः प्राप्तं अस्य वर्गः कर्तव्यः। वर्गः क्रियते चेत् यस्य वर्गमूलं कृतं तत् भवेत्, तदा एव सत्करणी इति वक्तुं शक्यते। अधुना करणी द्वयं, करणी दश, करणी पञ्च इत्यस्य वर्गः कर्तव्यः। वर्गकरणार्थं सूत्रं वर्तते समद्विघात कृतिरुच्यते, अथा द्विवारं समानया संख्या गुणनीया। करणी द्वयं, करणी दश, करणी पञ्च, करणी द्वयं, करणी दश, करणी पञ्च। अधुना अनयोः द्वयोः अभियति यदि द्वाभ्यां द्वयं गुण्यते चेत् करणी चतुष्टयं, द्वाभ्यां दश गुण्यते चेत् 20, द्वाभ्यां पञ्च गुण्यते चेत् 10, द्वाभ्यां दशभिः द्वयं गुण्यते चेत् 20, दशभिः दश गुण्यते चेत् 100, दशभिः पञ्च गुण्यते चेत् 50, पञ्चभिः द्वयं गुण्यते चेत् 10, पञ्चभिः दश गुण्यते चेत् 50, पञ्चभिः पञ्च गुण्यते चेत् 25। अधुना यस्य मूलं कर्तुं शक्यते तस्य मूलं कर्तव्यम्। अधुना चतुर्णां मूलं 2, 20 न भवति, 10 इत्यस्य अपि न भवति, 20 अपि नैव, 100 इत्यस्य भवति 10, इतोपि अत्र 5 इत्यस्य भवति। अधुना यत् प्राप्तं तेषां योगः कार्यः। योगः क्रियते चेत् 17 लभ्यते। अनन्तरं यत् अवशिष्टं तत् लेखनीयं। 20, 20, 20, 20 इतोपि 10, 10। अधुना अग्रे 50, 50 इति प्राप्तम्। अधुना द्वयोः करणयोः योगः कर्तव्यः। तस्मात् सूत्रं वर्तते योगं करण्योर्महतिं प्रकल्प्य वधस्य मूलं द्विगुणं लघुञ्च इत्यादिना सूत्रेण योगः क्रियते चेत् अनयोः करण्योः योगः 80, अनयोः करण्यो योगः 200, अनयोः करण्यो योगः 200, अनयोः करण्यो योगः 40 इति। अधुना 17 रूपं 80, 40, 200 इति प्राप्तम्। उभयं समानम्। अतः वक्तुं शक्यते इयं करणी सत्करणी असत्करणी नास्ति इति उक्त्वा विरमामि।